श्रिय नमः ॐ लोकदात्रे नमः ॐ ब्रह्ममात्रे नमः ॐ पद्मनेत्राय नमः ॐ पद्ममुख्यै नमः ॐ प्रसन्नमुखपद्माय नमः ॐ पद्मकान्त्यै नमः ॐ बिल्बवनस्ताय नमः ॐ विष्णुपत्न्यै नमः ॐ विचित्रक्षौमदारिण्यै नमः ॐ ॐतुश्रोण्यै नमः ॐ पक्वबिल्वफलापीनतुङ्गस्तन्यै नमः ॐ सुरक्तपद्मपत्रापकरपादतलायै नमः ॐ शुभायै नमः सरत्नाङ्गदकेयूरकाञ्चीनूपुरशोभितायै नमः ॐ यक्षकर्दमसंलिप्तसर्वाङ्गायै नमः ॐ कटकोज्ज्वलायै नमः ॐ माङ्गल्याभरणैश्चित्रैर्मुक्ताहारैर्विभूषितायै नमः ॐ ताटङ्कैरवतंसैश्च शोभमानमुकाम्बुजायै नमः पद्महस्तायै नमः ॐ हरिवल्लभायै नमः ॐग्यजुस्सामरूपाय नमः ॐ विद्यायै नमः ॐ अब्धिजाय नमः